श्रीदुर्गाष्टोत्तरनामस्तोत्रम्। श्रीश्वर उवाच। शतनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। सती साध्वी भव, ॐ सती साध्वी भव प्रीता भवानी भवमोचनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चन्द्रघण्टा महातपा, मनोबुद्धि अहङ्कारा चित्तरूपा चिता चितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनन्ता भाविनी भाव्या भव्या भव्या सदागति, शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा, सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी, अपर्णा निकपर्णा च पाटला पाटलावती, पटाम्बरपरिधाना कलमञ्जिररञ्जिनी, अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी, वनदुर्गा च मातङ्गी मतङ्गमणिपूजिता, ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृति, विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा, बहुला बहुलप्रेमा सर्ववाहनवाहना, निशुम्भ शुम्भननी महिषासुरमर्दिनी, मधुकैटवहन्त्री च चण्डमुण्डविनाशिनी, सर्वासुरविनाशा च सर्वदानवघातिनी, सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी, कुमारी चैककन्या च कैशोरी युवती यतिः, अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा, मुक्तकेशी घोररूपा महाबला, अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोधरी, शिवदूती कराली च अनन्ता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी, यैदं प्रपठे नित्यं दुर्गा नाम शताष्टकं, नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती, धनं धान्यं सुतं जायं हयं हस्तिनमेव च, चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं, कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं, पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं, तस्य सिद्धिः भवेद्देवी सर्वैः शूरवरैरपि, राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात्, गुरुचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण, विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारी, भौमावास्या निशामग्रे चन्द्रे शतभिषां गते, विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदं। तत्श्री विश्वसारतन्त्रे दुर्गाष्टोत्तरनामस्तोत्रं समाप्तं। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी जगदीश्वरी। ॐ जगदम्बायै दुर्गादेव्यै नमः।